जय जय देवी जय जय देवी दुर्गा दुर्गादेवी चनकदुर्गादेवी दुर्गा देवी चरणं, देवी, चरणं, देवी कवचं थटीन श्लोका नानाभरण सोभाट्या नानारत्नो बशोभितागा श्रेष्ठैश्च मौक्तिकैः सर्वा दिव्या हारप्रलम्बिभिः इन्द्रनीलैर्मघानिलैः बद्मरागैः दृश्यन्ते रदमारूढा दिव्यक्रोधसमाकुलागा सङ्गं चक्रं कदां शक्तिं हलं च मुसलायुधं केडगं दोमरं चैव परशुम्बासमेव च कुन्दायुधं त्रिशूलं च चा, सर्ङ्गमायुधमुत्तमं नैत्यानां देवनाशाय भक्तानांभयाय च तारयन्त्यायुधानीतं देवानाम् च हिताय वै नमस्ते स्तु महारौत्रे महाघोरमुक्रमे महाबले मगोत्सागे महाभयविनाशिनि त्रा मां देवी दुष्प्रेक्ष्ये चतॄणाम्भयवद्दिनी प्राच्यां रक्षतु मामैन्द्री आग्नेयामग्निदेवता दक्षिणे वतु वारागी नैरृत्यां गड्गदारिणी प्रतीच्यां वारुणी रक्षेत् वायव्यां मृगवाहिनी उदीच्याम् पादुकौपेरी ईशान्यां शूलतारिणी भू त्वं ब्रह्माणि मे रक्षेतस्तात्वैष्णवी तथा एवं दसर्दिशो रक्षे चामुण्डासववाघना जया मामक्रदपादु विजया पा पादु पृष्ठतगा अजिता वामपास्वे तु दक्षिणे च पराजिता शिकां मे द्योतिनि रक्षेतु मामूत्नी व्यवस्थिता मालादरि ललाडे च प्रभो नेत्रयो चित्रनेत्रा च यमकण्डा तु बाष्पके त्रिनेत्रा च त्रिशूलेन प्रभोर्मद्ये च चण्डिका रङ्गिणी सक्षुशोर्मन्द्ये श्रोत्रयो द्वारवासिनी कपोलौकालिका रक्षेत् कन्नमूलेतु शङ्करी नासिकायां सुगन्धा च उत्तरोष्टे च चा अदरे सा मृदा जिह्वायां च सरस्वती तन्दान् रक्षतु कौमारी कण्डते से तु चण्डिका कण्डिकां चित्रकण्डा च च दालुके कामाक्षी शिभुगं रक्षेत् वासं मे सर्वमङ्गला क्रीवायां भद्रकाली च पृष्टवं से धनुत्तरी नीलक्रीवा भगिकण्डेनलिकां नलकूपरी स्कन्दयो गट्किणी रक्षेत् बहूमे वज्रतारिणी हस्तयो तण्डिनी रक्षेदम्बिका साङ्गुलीषु च न काञ्चूलेश्वरी रक्षेत् नरेश्वरी। रक्षेन्नरेश्वरी હરીએન્ રામાનુદાસ સમસ્ત સુખિનો સર્વે જ સુખિનો